ओम मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तद्धितेषु ठञ्विधिप्रकरणे भवामः। प्रकरणस्यास्य अस्माकं क्रमे तत्र प्रथमः पाठः गतपाठः प्रवृत्तः। तत्र सर्वादौ अस्माभिः सूत्रं पठितं व्युष्टादिभ्योऽण् इति। व्युष्टादिगणे पठितेभ्यः शब्देभ्यः तत्र दीयते कार्यम् इत्यस्मिन् अर्थे अण् इति प्रत्ययः भवति। व्युष्टे दीयते कार्यं वा वैयुष्टम् इति रूपं साधितम्। व्युष्टतीर्थसङ्ग्रामप्रवास इत्यादयः शब्दाः अस्मिन् गणे पठिताः सन्ति इति मूले एव उक्तम्। तदनन्तरं क्वचित् अग्निपदादिभ्य उपसङ्ख्यानमिति वार्तिकस्यापि पाठः दृश्यते। अग्निपदादिभ्यः अपि तत्र अणः उपसङ्ख्यानं कर्तव्यं। तत्र दीयते तत्र कार्यम् इत्यनयोः अर्थयोः। अग्निपदे दीयते कार्यं वा आग्निपदम् इति तत्र उच्यते। एवमेव पैलुमूलम् इति च पीलुमूले दीयते कार्यं वा पैलुमूलमिति भवति इति च उदाहरणान्तरं साधितम्। ततः तेन यथा कथा च हस्ताभ्यां नयतौ इति अग्रिमं सूत्रम् अस्माभिः पठितं। तृतीयान्तात् यथा कथा च इत्यस्मात् शब्दात् तृतीयान्तात् हस्त इत्यस्मात् शब्दात् च तत्र अणयतौ प्रत्ययो भवतः। तत्र उक्तं मूले यथा कथा च इति अव्ययसङ्घातात् तृतीयान्तात् हस्तशब्दान्तात् हस्तशब्दाच्च यथासङ्ख्यम् अणयतौ स्तः। अर्थाभ्यां तु यथासङ्ख्यं नेष्यते इति तत्र उक्तम्। यथा कथा च दीयते कार्यं वा याथा कथाचम् इति तत्र उक्तम्। ततश्च अनादरेण देयं कार्यं वेत्यर्थः इति तस्य अर्थः दृष्टः। हस्तेन दीयते कार्यं वा हस्त्यं, हस्तेन दीयते कार्यं वा, हस्तेन दीयते हस्तं कार्यं वा हस्त्यं भवति इति चापि पठितं। ततः सम्पादिनीति सूत्रं पठितं। तत्र सम्पादः सम्पत्तिः अथवा शोभः सः अस्य अस्ति इति सम्पादी। एवं खलु तृतीयान्तात् सम्पादिन्यर्थे यथा विहितं प्रत्ययो भवति। करणवेष्टकाभ्यां सम्पादि कारणवेष्टकिकं मुखम् इति उदाहरणं तत्र पठितं। करणालङ्काराभ्याम् अवश्यं शोभते इति तस्य अर्थः दृष्टः। तदनन्तरं कर्मवेषाद्यत इति सूत्रं पठितं। कर्मणा सम्पादि कर्मण्यं शौर्यम् इति तस्य उदाहरणं दृष्टं। वेषेण सम्पादि वेष्टो नटः इति उदाहरणान्तरं दृष्टं। ततश्च तत्र वेषः नाम कृत्रिमः आकारः इत्यपि तत्र उक्तं। वेषशब्दस्य अर्थः मूले एव उक्तः। ततः तस्मै प्रभवतिसन्तापादिभ्यः इति सूत्रम् अस्माभिः पठितं। तत्र सन्तापाय प्रभवतिसान्तापिकः इति एकम् उदाहरणं दृष्टं। साङ्ग्रामिकः इति च अन्यानि उदाहरणानि दृष्टानि। सन्तापादिगणे पठिताः शब्दाः अपि दृष्टाः। ततश्च योगाद्यच्च इति सूत्रं पठितं। योगाय प्रभवति योग्यः ठञ् अपि पक्षे भवति, अपि च अतः यौगिकः योगाय प्रभवति यौगिकः इति रूपं भवति। तदनन्तरं कर्मण उक इति सूत्रं पठितं। कर्मणे प्रभवति इति कार्मुकं। ततः समयस्य प्राप्तम् इति समयः प्राप्तः अस्य इति सामयिकम् इति रूपं तत्र पठितं। ततश्च ऋतोरण్ इति सूत्रं पठितं। ऋतुः प्राप्तः अस्य इति आर्तवम् इति रूपं तत्र पठितं। ततः उपवस्त्रादिभ्य उपसङ्ख्यानम् इति वार्तिकमपि क्वचित् दृश्यते इति तस्यापि उदाहरणद्वयं दृष्टम्। उपवस्ता प्राप्तः अस्य औपवस्त्रं, प्राशिता प्राप्तः अस्य प्राशित्रम् इति रूपद्वयं दृष्टं ऋकारान्तशब्दात् तत्र अणि सति।
ततः कालाद्यत् इति सूत्रं पठितं। कालः प्राप्तः अस्ति काल्यं शीतं। प्रकृष्टे ठञ् इति अग्रिमं सूत्रं पठितं। तत्र कालात् इत्येव तस्य इत्येव तदस्य इति च प्रकृष्टशब्दस्य अर्थः उक्तः तत्र दीर्घः। तादृशः कालः अस्य अस्ति इति कालिकं वैरम्। तदनन्तरं प्रयोजनम् इति सूत्रं पठितं। तदस्य इत्येव इन्द्रम् अहः नैव इन्द्रमहः प्रयोजनम् अस्य इति ऐन्द्रमहिकम्। प्रयोजनम् अर्थात् फलं कारणञ्च अत्र विवक्षितं भवति। तदनन्तरं विशाखाषाढादण्डमन्थदण्डयोः इति सूत्रम् अस्माभिः आरब्धम्। अस्य सूत्रस्य अर्थः अस्माभिः दृष्टः। आभ्याम् अण् स्यात् प्रयोजनम् इत्यर्थे। क्रमात् मन्थदण्डयोः अर्थयोः इति च तत्र अस्माभिः अस्य सूत्रार्थः एव केवलः दृष्टः इति एतावान् विषयः अस्माभिः गते पाठे पठितः। अधुना तावत् तत्र अग्रिमः पाठः आरब्धः भवति। तद्धितेषु ठञ्-विधिप्रकरणस्य अस्य अस्माकं क्रमे द्वितीयः पाठः अधुना तत्र आरभ्यते। तत्र तदेव व्याख्यायाः अन्तिमा पङ्क्तिः गतपाठस्य अन्ते एवमासीत्। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तिः इत्थमासीत्। विशाखाशब्दात् आषाढशब्दात् च प्रथमान्तात् अस्य प्रयोजनमित्यर्थे अण् स्यात्। समुदायेन मन्थे दण्डे च क्रमादगम्ये सति इत्यर्थः। तदाह आभ्यामिति इत्यतः अग्रे अस्माभिः अधुना पठ्यते। कथयति आदौ तत्र दण्ड अपि च मन्थ अनयोः अर्थं कथयन् अस्ति व्याख्यातः। तत्र कथयति स्थूणामेकां निखाय इति। तत्र निखाय नाम खननं कृत्वा इति भावः। तर्हि तत्र स्थूणा इत्यस्य शब्दस्य कः अर्थः इति चेत् तत्र गृहस्तम्भविशेषः इत्युच्यते। तत्र निखाय नाम खननं कृत्वा तस्यां रज्जुद्वयम् अधरोत्तरम् आसज्य स्थूणपरिमितं खननम् अधः कर्तव्यं। स्थूणामितं खननम् अधः कर्तव्यं। तत्र रज्जुद्वयं स्थाप्यते। निखाय नाम निखननम् इति तु न स्यात्। नाम खननम् इति अर्थः तु न विवक्षितः स्यात्। अस्तु पश्यामः एकवारं समग्रमपि पठित्वा आगच्छामः। रज्जुद्वयम् अधरोत्तरम् आसज्य नाम तत्र रज्जुद्वयं संस्थाप्य इत्यर्थः। कथयति तयोः रज्जोः मन्थनदण्ड ऊर्ध्वमासज्यते। नाम मन्थनदण्डः यः वर्तते सः ऊर्ध्वं प्रति आसज्यते नाम स्थाप्यते इति भावः। एवं खलु। तत्र कथयति येन रज्ज्वा भ्रमितेन दधि विलोड्यते। एवं खलु। इति स्थितिः। येन रज्ज्वा भ्रमितेन येन भ्रमितेन रज्ज्वा रज्जुशब्दः अत्र पुल्लिङ्गे स्वीकृतः अस्ति वा इति। येन रज्ज्वा भ्रमितेन दधि विलोड्यते इति स्थितिः। नाम अत्र गतपङ्क्तिद्वये किम् उच्यते चेत् स्थूणामेकां निखाय नाम भूमौ एकां स्थूणां स्थापयामः। नाम दण्डविशेषः अस्ति, काष्ठदण्डविशेषः। एवं खलु। तस्यां रज्जुद्वयम् अधरोत्तरम् आसज्य तत्र रज्जुद्वयं स्थाप्यते। तयोः रज्जोः मन्थनदण्डः
तस्मिन् रज्जौ मन्थनदण्डः अपि एकः भवति, सः तस्याः स्थूणायाः उपरि स्थाप्यते। तस्य मन्थनदण्डः ऊर्ध्वमासज्यते, नाम तस्य ऊर्ध्वं भागं प्रति स्थाप्यते सः मन्थनदण्डः। कथयति येन रज्ज्वा भ्रमितेन, रज्जुशब्दः अत्र पुल्लिङ्गेन स्वीकृतः इति मम भाति, द्रष्टव्यः। पुल्लिङ्गे अपि स्यात् रज्जुशब्दः इति द्रष्टव्यं, स्त्रीलिङ्गे अद्यावधि श्रुतः, अस्तु स्यात् पुल्लिङ्गे अपि। कथयति भ्रमितेन दधि विलोड्यते इति स्थितिः, रज्जुद्वारा तत्र दध्नः विलोडनं क्रियते, एवं खलु। तत्र स्थूणा मन्थः इत्युच्यते, नाम या स्थूणा वर्तते सा स्थूणा मन्थः इत्युच्यते। मन्थानाख्य दण्डः उच्यते। दण्डविषये अपि कथयन्नस्ति, नाम मन्थानाख्यः यः दण्डः वर्तते सः दण्डः इत्युच्यते। एवं खलु। मन्थशब्दः तु नाम स्थूणाविशेषः, नाम यस्य उपरि तत्र मन्थनदण्डः स्थाप्यते, यस्याः उपरि सा स्थूणा भवति, नाम सः पृथक् दण्डविशेषः कश्चन भवति, तस्य उपरि मन्थनदण्डः स्थाप्यते। अग्रे किमुक्तं तत्र मन्थनाख्यः दण्डः, मन्थनाय अथवा मन्थनाख्यः यः दण्डविशेषः भवति, येन मन्थनं क्रियते, दध्नः मन्थनं क्रियते, नवनीतं खलु लब्धं भवति पश्चात्, सः दण्डः इत्युच्यते। तर्हि मन्थ अपि च दण्ड इत्यनयोः शब्दयोः अर्थः अत्र स्फुटीकृतः वर्तते व्याख्यात्रा। कथयति अनयोः वैशाखशब्दः आषाढशब्दश्च रूढौ, नाम मन्थदण्डार्थयोः, मन्थार्थे वैशाखशब्दः, दण्डार्थे आषाढशब्दश्च, मन्थदण्डार्थयोः एतौ शब्दौ रूढौ स्तः, नाम रूढ्या प्रयुज्येते। यद्यपि मासवाचकौ अपि एतौ शब्दौ स्तः, परन्तु मन्थार्थे वैशाखशब्दः, दण्डार्थे च आषाढशब्दश्च प्रयुज्यते। मन्थः नाम कः, दण्डश्च नाम कः इति पूर्वम् उक्तमेव। नाम दध्नः विलोडनाय प्रयुज्यमाणं दण्डविशेषद्वयम् एव इदं, विशेष एव अयं। सम्यक्। कथयति तत्र अवयवार्थाभिनिवेशः न कर्तव्यः, तत्र अवयवार्थस्य अभिनिवेशः न कर्तव्यः। क्व, तत्र नाम कुत्र, तत्र नाम दण्ड इत्यर्थे नैव, मन्थार्थे यः वैशाखशब्दः प्रयुक्तः, दण्डार्थे च यः आषाढशब्दः प्रयुक्तः, तत्र अवयवार्थाभिनिवेशः न कर्तव्यः, नाम प्रकृतिप्रत्ययोः विभागं कृत्वा प्रकृतेः अयमर्थः, प्रकृतप्रत्ययस्य अयमर्थः, अतः अत्र तु अर्थानुसारं कथं वा मन्थार्थः दण्डार्थः च लभ्यते इति एतादृशः अभिनिवेशः, अर्थस्य अभिनिवेशः एव न कर्तव्यः। यथा रूढ्या मन्थार्थे वैशाखशब्दः प्रयुज्यमानः अस्ति तथैव स्वीकर्तव्यः। यथा च रूढ्या एव अथवा रूढतया एव आषाढशब्दः दण्डार्थे स्वीक्रियमाणः वर्तते, सोऽपि तथैव स्वीकर्तव्यः, तत्र परिवर्तनं किमपि न कर्तव्यम् इति भावः। समीचीनं। तर्हि मन्थ अपि च दण्ड इत्यनयोः शब्दयोः अर्थः अत्र उक्तः। ततः अग्रे उच्यते विशाखाप्रयोजनमस्य वैशाखो मन्थः इति। यस्य प्रयोजनं विशाखा भवति सः विशाखाप्रयोजनम् अस्य इति वैशाखो मन्थः इत्युच्यते। नाम यस्य निर्माणे विशाखा इत्याख्यं नक्षत्रं प्रयोजनं भवति तादृशः मन्थविशेषः वैशाखः इत्युच्यते। एवं खलु। तर्हि विशाखा इत्यस्मात् शब्दात् अणप्रत्ययः भवति, एवं खलु। अतः अणि सति तत्र वैशाख इति रूपं सिद्धं भवति, आदिवृद्धिः भवति, आलोपः भवति, वैशाखसु सस्य ऋतुविसर्गः वैशाखः इति रूपं सिद्धं भवति।
सम्यक्। ततश्च आषाढो दण्डः इति तत्रापि तदेव, नाम आषाढः प्रयोजनम् अस्य दण्डस्य इत्यस्मिन् अर्थे तत्र आषाढः इत्यस्मात् शब्दात् अणप्रत्ययः विधीयते, आदिवृद्धिः भवति, आलोपः भवति, आषाढः आषाढः इति रूपं सिद्धं भवति इति। तर्हि पूर्वमुक्तम् अनयोः वैशाखशब्दः आषाढशब्दश्च रूढौ, नाम रूढशब्दयोः व्युत्पादनमत्र क्रियमाणं वर्तते। विशाखाषाढादन्मन्थदण्डयोः, विशाखशब्दात् अण्, आषाढशब्दाच्च अण्, अतः वैशाखः मन्थः, आषाढश्च दण्डः इति रूपद्वयं तत्र सिद्धं भवति। तर्हि तत्र अवयवार्थस्य अभिनिवेशः नाम तत्र कथं कथं मूलतः शब्दः सिद्ध्यति, ततः एव दण्डार्थः कथं लभ्यते इति मूलतः अर्थचेष्टा न कर्तव्या इति अस्य अभिप्रायः अस्ति व्याख्यातुः इति मम भाति। अन्यथा पश्चादपि वयं व्युत्पत्तिं तु अत्र प्रकटयन्तः स्मः एव खलु। विशाखाशब्दात् अणप्रत्ययं कुर्मः मन्थार्थे, आषाढः इत्यस्मात् शब्दात् अणप्रत्ययं कुर्मः दण्डार्थे, सम्यक्। अत्र अतः अभिनिवेशः न कर्तव्यः इत्यस्याः पङ्क्तेः कृते तत्र प्रौढग्रन्थप्रामाण्यमपि द्रष्टव्यं। तत्त्वबोधिनिकारः कथयति पश्यन्तु। वैशाखाषाढशब्दौ रूढिरूपेण दण्डयोर्वर्तेते। अस्तु, तयोस्तु यथा कथञ्चित् व्युत्पत्तिः क्रियते इति हरदत्तः, नाम एषा यथा कथञ्चित् व्युत्पत्तिः उच्यते दण्डार्थे इति हरदत्तस्यापि मतं तत्त्वबोधिनिकारेण प्रदत्तं वर्तते। परन्तु अस्माभिः तु सामान्येन सूत्रविधानानुसारं व्युत्पत्तिः तत्र उक्ता एव। समीचीनम्। ततः तत्र वार्तिकमुच्यते। सूत्रस्थः अयमेव विशेषः। वार्तिकमस्ति प्रायः चूडादिभ्य उपसङ्ख्यानम् इत्युच्यते। चूडा आदौ येषां ते चूडादयः नाम केचन शब्दाः, उपसङ्ख्यानं नाम अणः उपसङ्ख्यानं कर्तव्यं। तदेव व्याख्याता कथयन्नस्ति। चूडादिभ्यः नाम चूडादिगणपठितेभ्यः शब्देभ्यः प्रथमान्तेभ्यः, तत्रापि कीदृशाः ते अपेक्षिताः, प्रथमान्ततया अपेक्षिताः। प्रथमान्तेभ्यः अस्य प्रयोजनमित्यर्थे अण् इत्यर्थः। अस्य प्रयोजनमित्यस्मिन् अर्थे अण् इति प्रत्ययो भवति इति भावः। समीचीनं। तत्र रूपं साध्यते चौडम् इति उच्यते। चूडाप्रयोजनमस्य इति विग्रहः इति। एवं किल। तर्हि चूडा अण्, चूडासंस्कारविशेषः अत्र विवक्षितः। चूडा अण्, आदिवृद्धिः आलोपः, तत्प्रयोजनम् अस्य संस्कारविशेषस्य, एवं खलु। अथवा संस्कारकर्मविशेषः कर्म वा तच्चौडं भवति। श्रद्धाशब्दः अपि तत्र पठ्यते, तत्र उच्यते श्रद्धाश्राद्धं। ततः पूर्वं कथयन्नस्ति डलयोरभेदात् चौलमित्यपि। डलयोः अभेदं केचन मन्वते, अथवा तथा नियमः अपि अस्ति। डलयोः अभेदात् चौलम् इत्यपि रूपं केचन कथयन्ति। चूला प्रयोजनमस्य कर्मणः इति चौलं कर्म। समीचीनं। ततः अग्रे उदाहरणान्तरमपि अस्ति। तद् एवं श्रद्धाश्राद्धं मूले उक्तं खलु, कथयति श्रद्धाप्रयोजनमस्य इति विग्रहः एवमुच्यते। श्रद्धाशब्दात् अणिश्राद्धम् इत्यर्थः। श्रद्धाशब्दात् अणप्रत्ययः विधीयते। अणिसति तत्र
यः आ वर्तते सः आ यः वर्तते सः लोपं प्राप्नोति, आदिवृद्धिः भवति। श्राद्ध आदौ आदिवृद्धिः, तदनन्तरम् अलोपः कर्तव्यः। श्राद्ध अश्राद्धासु पूर्वरूपं श्राद्धम् इति रूपं सिद्धं भवति। कथयति अत्र प्रयोजनशब्दः कारणवाची, श्रद्धाहेतुकम् इति यावत्। श्रद्धा प्रयोजनम् अर्थात् कारणम् अस्य कर्मणः इति श्राद्धं, श्रद्धाहेतुकं, श्रद्धाहेतुः यस्य तत् श्रद्धाहेतुकं समासान्तकप्रत्ययः भवति, कप् प्रत्ययः भवति। सम्यक्। एतावान् विशेषः अस्मिन् सूत्रे वर्तते। इदानीम् अग्रे अत्र सूत्रमुच्यते अनुप्रवचनादिभ्यश्चः इति। तत्र अनुप्रवचनादिभ्यः इति पञ्चम्यन्तं पदं भवति। कथं विग्रहः? द्वितीयं पदं छः इति भवति, परन्तु अनुप्रवचनादिभ्यः इत्यत्र विग्रहः अनुप्रवचनम् आदिः येषां ते अनुप्रवचनादयः, तेभ्यः अनुप्रवचनादिभ्यः। तदनन्तरं तत्र प्रकृते किं किम् अनुवर्तते इति चेत् प्रयोजनम् इति सूत्रं, समयस्तदस्य प्राप्तम् इत्यस्मात् तदस्य इति अनुवर्तते। तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च समर्थानां प्रथमाद्वा इत्येते च सर्वेपि तत्र अनुवर्तन्ते। समीचीनम्। ततः तत्र उच्यते सूत्रार्थं पश्यन्तु। प्रथमान्तात् अनुप्रवचनादिशब्दात् अस्य प्रयोजनमित्यर्थे छः स्यादित्यर्थः, च प्रत्ययः भवति इति सूत्रस्य अर्थः। अनुप्रवचनादिगणे ये शब्दाः पठिताः वर्तन्ते तानपि अत्र पठामः सकृत्। अनुप्रवचन, उत्थापन, उपस्थापन, संवेशन, प्रवेशन, अनुप्रवेशन, अनुवासन, अनुवचन, अनुवाचन, अन्वारोहण, प्रारम्भण, आरम्भण, आरोहण एते शब्दाः अनुप्रवचनादिगणे पठिताः भवन्ति। व्याख्याता अग्रे कथयति अनुप्रवचनं नाम उपनयनाङ्गं किञ्चित् कर्म। उपनयनसंस्कारे एव क्रियमाणं किञ्चित् कर्म भवति, उपनयनाङ्गभूतं कर्म। आश्वलायनसूत्रे प्रसिद्धम्, आश्वलायनसूत्रे तद् उच्यते। समीचीनम्। अग्रे कथयति समापनात् एवम् अग्रे तु सूत्रमस्ति, परन्तु अस्माभिः उदाहरणं साधनीयम् एकं मूले प्रदत्तम् अनुप्रवचनं प्रयोजनम् अस्य अनुप्रवचनीयं। तत्र अनुप्रवचन इत्यस्मात् शब्दात् छप् प्रत्ययः, तस्य स्थाने इ आदेशः। अनुप्रवचन इत्यत्र नकारोत्तरवर्ती यः अकारः तस्य लोपः। अनुप्रवचनीय सु पूर्वरूपं च विधाय अनुप्रवचनीयम् इति रूपं तत्र सिद्धं भवति। सम्यक्। ततः अन्येपि शब्दाः अस्य गणस्य स्वीकर्तुं शक्यन्ते, छप् प्रत्ययान्ततया तेषां रूपसिद्धिः च वक्तुं शक्यते। अग्रे अत्र सूत्रम् अग्रिमं वर्तते समापनात् सपूर्वपदात् इति। समापनात् इति पञ्चम्यन्तं, पञ्चमीविभक्तेः एकवचनान्तं रूपं भवति। सपूर्वपदात् इति अपि पञ्चम्यन्तं भवति, पञ्चमीविभक्तेः एकवचनान्तं रूपं भवति। सम्यक्। तत्र विद्यमानं पूर्वपदं यस्य तत् सपूर्वपदम्, अथवा पूर्वपदेन सहितं यत् तत् सपूर्वपदं, तस्मात् सपूर्वपदात् इति बहुव्रीहिसमासः तत्र भवति। ततः प्रकृते सूत्रार्थः ज्ञातव्यः। तदर्थमत्र किं किम् अनुवर्तते इत्यपि द्रष्टव्यं।
अनुप्रवचनादिभ्यश्चः इत्यस्मात् सूत्रात् छः इत्यनुवर्तते। प्रयोजनम् इत्यस्य अनुवर्तनं वर्तते। समयस्तदस्य प्राप्तम् इत्यस्मात् तदस्य इत्यनुवर्तते। तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च समर्थानां प्रथमाद्वा एते च अधिकाराः अत्र लभ्यन्ते। ततश्च तत्र सूत्रार्थः उच्यते। व्याख्यातारं पश्यन्तु। स पूर्वपदात् समापनशब्दात्। कः शब्दः? समापनशब्दः। स कीदृशः अपेक्षितः? पूर्वपदसहितः अपेक्षितः। तस्मात् पूर्वं किञ्चन पदान्तरं स्यात्। अस्य प्रयोजनमित्यर्थे छ स्यात् इत्यर्थः। छ इति प्रत्ययो भवति इति अर्थः। सम्यक्। तत्र उदाह्रियते। मूले पश्यन्तु। व्याकरणसमापनं प्रयोजनम् अस्य व्याकरणसमापनीयः। तत्र व्याकरणस्य समापनं व्याकरणसमापनम् एवं किल। तत्प्रयोजनं वर्तते अस्य इत्यस्मिन् अर्थे। व्याकरणसमापन इति शब्दात् छ प्रत्ययः तस्य स्थाने ईयादेशः। व्याकरणसमापन ईय व्याकरणसमापन् ईय व्याकरणसमापनीय। ततः सुप्रत्ययः सस्य ऋत्वे विसर्गे सति व्याकरणसमापनीयः इति रूपं सिद्धं भवति। सम्यक्। अग्रे कथ्यते मङ्गलाचार इति शेषः। अयं मङ्गलाचारः अथवा मङ्गलाचरणं वा मङ्गलाचारः वा। अस्य प्रयोजनं किम् अस्ति? व्याकरणं समापनीयम् अस्ति। इदानीं मङ्गलादीनि मङ्गलमध्यानि मङ्गलान्तानि च शास्त्राणि प्रथन्ते इति आरम्भे पठितं खलु। अतः तत्र तस्य प्रयोजनं भवत्येव। परन्तु अत्र समापनशब्दः सपूर्वपदः यदि तदा एव अस्य प्रयोजनम् इत्यस्मिन् अर्थे छ प्रत्ययः वक्तव्यः इति भावः। समीचीनम्। इति एतावान् विशेषः अस्मिन् सूत्रे वर्तते। इदानीं तत्र अग्रिमं सूत्रं वयं पठामः। तच्च वर्तते एवम्। ऐकागारिकट्चौरे इति। तत्र ऐकागारिकट् इति एकं पदं वर्तते। चौरे इति द्वितीयं पदं वर्तते सप्तम्यन्तम्। ऐकागारिकट् इति प्रथमान्तं पदं वर्तते। सम्यक्। प्रकृते प्रयोजनम् इत्यनुवर्तते। समयस्तदस्य प्राप्तम् इत्यस्मात् सूत्रात् तदस्य इत्यनुवर्तते। तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च समर्थानां प्रथमाद्वा इत्येते च अधिकाराः अत्र अनुवर्तन्ते। समीचीनम्। ततः सूत्रार्थः अग्रे उच्यते। एकम् अगारं प्रयोजनम् अस्य। नैव किमुक्तम्? एकम् अगारं प्रयोजनं प्रयोजकम् अस्य चोरस्य। तत्र प्रयोजनम् इत्यस्य अर्थः प्रयोजकम् इति कृतवान् अस्ति। अस्तु पश्यामः। एकम् अगारम्। अगारं नाम गृहविशेषः, प्रकोष्ठविशेषः, गृहविशेषः इति वक्तुं शक्यते। प्रयोजनं तदनन्तरं प्रयोजकम् अस्य इत्यपि कथयति। अस्तु पश्यामः। अस्य चोरस्य इति विग्रहे एकागारशब्दात् इकट् प्रत्यये ऐकागारिकट् इति निपात्यते। नाम ऐकागारिकट् इति शब्दः एव निपात्यते। सः टित् वर्तते। ऐकागारिका इत्येव तत्र सिद्ध्यति। समीचीनं। परन्तु एकागारशब्दात् इकट् इति कथयन् अस्ति। तर्हि निपातनादेव आदिवृद्धिरपि वक्तव्या। सत्यं। यतः इकट् इति कथयामः यदि इकटि तु आदिवृद्धिनिमित्तमेव किमपि न दृश्यते। ञित् नास्ति, अणित् नास्ति, किदपि नास्ति। अग्रे कथ्यते टित्वं ञीबर्थं। स्त्रीलिङ्गे ञी भवतु तदर्थम् इकट् इत्यस्य टित्वं कृतं वर्तते। एवं खलु। अग्रे कथयति प्रयोजनमित्येव सिद्धे चोरे एव इति नियमार्थं सूत्रं। नाम प्रयोजनमित्यनेनैव सिद्धं भवति।
तथापि चोरे चोरार्थे गम्यमाने इति नियमार्थे इदं सूत्रं भवति इति भावः। एवं खलु प्रयोजनं चेत् एतस्मात् तर्हि ठञ् सिद्धिः भवति स्म इति भावः। ऐकागारिकशब्दस्तु ठञा अपि सिद्ध्यति स्म, परन्तु चोरार्थे एव अयं शब्दः इति निपात्यते, न तु अन्यस्मिन् कस्मिन् अर्थे। कथयति एकम् इत्यस्य विवरणम् असहायम् इति मूले पश्यन्तु। एकम् अर्थात् असहायम् अगारम् अर्थात् प्रयोजनम् अस्य। एकम् असहायम् अगारम् अर्थात् गृहविशेषः खलु। प्रयोजनम् अस्य अग्रे उक्तं मुमुशिशोः मुमुशिशुः पश्यन्तु, तस्य अर्थं पश्यन्तु, व्याख्याता कथयति चौर्यं कर्तुम् इच्छोः। चोरस्य हि कथयति चोरस्य हि असहायम् अगारम् इष्टं। सः एकम् एव गृहं पश्यति यत्र यः कोऽपि इतस्ततः तस्य साहाय्यं कर्तुं न स्यात्, येन अहं हननादिकं कृत्वा अथवा चौर्यार्थं सर्वम् आनुकूल्यं तत्र पश्येयं, कोऽपि मां गृहीतुं यथा न शक्नुयात्, अहं तत्र झटिति एव चोरयित्वा ततः स्वकीयप्रयोजनसिद्धिं कुर्याम् इति। कथयति असहायम् अगारम् इष्टं गेहान्तरसत्त्वे चौर्यप्रकटनप्रसङ्गात् इति भावः। नाम सविधेव गेहान्तरं नाम गृहान्तरं यदि भवति अथवा अगारान्तरं यदि भवति कस्यचित्, तदा चौर्यस्य प्रकटनं भवति। जनाः गृह्णन्ति, ताडयन्ति सम्यक्तया। अतः तत्र एकशब्दः असहायार्थे अत्र अवगन्तव्यः सम्यक्। अतः ऐकागारिकः इति रूपम् अत्र निपात्यते, तत् सिद्धं भवति। ऐकागारिकः चौरः। स्त्रीलिङ्गे तु ऐकागारिकी इत्यपि भवति सम्यक्। एवं खलु। ततः कथयति चोरे किम् एकागारं प्रयोजनम् अस्य भिक्षोः इति वाक्यमेव। नाम चौर्यार्थे एव अथवा चोरार्थे एव अयम् ऐकागारिकशब्दः निपात्यते। एकागारं प्रयोजनं चोरस्य एव भवति इति नास्ति खलु, भिक्षोरपि भवति खलु। अत्र गत्वा भिक्षां याचे, सन्तृप्तिः भवति। तर्हि सः यदि एकम् असहायं गृहमेव पश्यति कश्चन भिक्षुकः भिक्षार्थं, तर्हि भिक्षुकाय अयम् ऐकागारिकशब्दः प्रयोक्तुं न शक्यते। तत्र तु वाक्यमेव भविष्यति एकागारं प्रयोजनमस्य भिक्षोः इति वाक्यमेव सम्यक्। अग्रे कथयति भाष्ये तु एकागारात् चोरे इत्येव सुवचम् इत्युक्तं। नाम एकागारात् चोरे कथयति प्रकृतत्वात् ठञ् सिद्धे इत्युक्तं। नाम ठञः अनुवर्तनं भवति, अतः आरम्भसामर्थ्यात् तत्र चौरार्थः एव ग्राह्यः भविष्यति। अतः इत्येव तत्र वक्तुं युज्यते। एकागारात् चोरे इत्येव यदि उच्यते स्म चेत् अपि सिद्ध्यति स्म इति उक्तं भाष्ये एतत् सूत्रविषये इति। एतावान् विशेषः अस्मिन् सूत्रे वर्तते। ततः अग्रिमं सूत्रम् अत्र उच्यते आकालिकडाद्यन्तवचने इति। सूत्रस्य पदच्छेदः आदौ द्रष्टव्यः। सूत्रे आकालिकट् इति एकं पदं भवति, प्रथमाविभक्तेः एकवचनान्तं भवति। आद्यन्तवचने इति सप्तम्यन्तं भवति, सप्तमीविभक्तेः एकवचनान्तमिदं पदं भवति। तत्र आदिश्च अन्तश्च आद्यन्तौ समीचीनं, तयोः वचनम् आद्यन्तवचनं। तस्मिन् आद्यन्तवचने एवं रीत्या षष्ठी तत्पुरुषसमासः ज्ञेयः। प्रकृते प्रयोजनम् इत्यनुवर्तते, समयस्तदस्य प्राप्तम् इत्यस्मात् तदस्य इत्यनुवर्तते।
तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च समर्थानां प्रथमात्वा इत्येते च सर्वेपि अनुवर्तन्ते। समीचीनम्। ततः प्रकृते तत्र उच्यते नाम सूत्रार्थः कर्तव्यः वर्तते। व्याख्याता कथयन्नस्ति समानकालौ इति बहुव्रीहिः। समानकालौ इति बहुव्रीहिः इति कस्य विषये उच्यमानं वर्तते? आकालिक्। समानकालौ आकालिक् इति विषये कथयन्नस्ति वा इति मूले कथयति खलु। आमामां सूत्रार्थे उक्तमस्ति मूले। किं समानकालौ आद्यन्तौ यस्य इति आकालिकः इति। नाम समानकालौ आद्यन्तौ यस्य इति आकालिकः, तत्र समानकालौ इति मूले उक्तं खलु, तत्र बहुव्रीहिः वर्तते इति भावः। समानः कालः ययोः तौ समानकालौ आद्यन्तौ यस्य, यस्य आदिः अन्तश्च उभयमपि समानकालिकं वर्तते, सः आकालिकः भवति इति भावः। आद्यन्तौ इति शब्दविषये कथयति उत्पत्तिविनाशौ इत्यर्थः। आदिः नाम उत्पत्तिकालः, अन्तौ नाम विनाशकालः इत्यर्थः। उत्पत्तिविनाशौ इत्यर्थः। सम्यक्। ततः कथयति समानकालस्य इति। सम्यक्। समानकालस्य, समानकालस्याकालः आदेशः इति। समानकालस्य आकाल इति आदेशः। आशु विनाशयति इत्यर्थः। कथयति अग्रे व्याख्यातां पश्यन्तु। समानकालशब्दस्य इकप्रत्यये परे, कः प्रत्ययः? इक इति प्रत्ययः परतः भवति, आकालादेशः निपात्यते इत्यर्थः। नाम आकालिकट् इति शब्दः वर्तते खलु वस्तुतः, तद् समानकाल इत्यस्य स्थाने आकाल इति आदेशः भवति। प्रत्ययः कः? इकट्। तस्य कः विशिष्यते? इक। आकाल इक। तदनन्तरं यस्य चैतन्येन लकारोत्तरवर्धनः अकारस्य लोपः भवति। आकाल इक, आकालिक। सुप्रत्ययः सस्य ऋत्विसर्गः सति आकालिकः इति रूपं साधनीयं वर्तते। आद्यन्तवचने इत्यस्मात् अयमर्थः आगतः। किं? समानकालौ आद्यन्तौ यस्य, सः कः भवति? आकालिकः। अस्मिन् अर्थे आकालिकशब्दः निपात्यते इति भावः। सम्यक्। कथयति अग्रे, ननु उत्पत्तिविनाशयोः एककालिकत्वम् असम्भव पराहतं। नाम उत्पत्तिविनाशौ यौ वर्तते तयोः एककालिकत्वं यद् वर्तते तद् असम्भवपराहतं वर्तते। नाम असम्भवेन पराहतं वर्तते। नाम असम्भवदोषः तत्र वर्तते। एकस्मिन् एव समये उत्पत्तिः अपि विनाशः अपि सम्भवति वा? न खलु। कथयति आशु विनाशी इत्यर्थः। अत आह नाम व्याख्या उदाहरणस्य अर्थं बोधयन्नस्ति, तत्र अभिप्रायः कः इति बोधयन्नस्ति। किम्? आशु विनाशी इत्यर्थः। आशु नाम झटिति शीघ्रम् एव विनाशं प्राप्नोति इति। नाम उत्पन्नः भवति परन्तु झटिति एव विनाशं प्राप्नोति इति। लक्षणां विनैवाह। नाम तत्र लक्षणायाः स्वीकारः अपि एतादृश अर्थे कर्तव्यः इति नास्ति। अतः इतोपि स्पष्टतां करोति तत्र कः अभिप्रायः इति कथयति। आशु शब्देन नाम किं ग्राह्यं तत्र? कीदृशी शीघ्रता, कीदृशी? आशु शब्दः नाम शीघ्रार्थे खलु प्रयुज्यते। कीदृशशैघ्र्यं तत्र विवक्षितमिति चेत् कथयति पूर्वदिने मध्याह्नादौ उत्पन्नस्य दिनान्तरे तत्रैव नश्वर इति वा इति। पूर्वदिने मध्याह्नादौ उत्पद्य, एवं किल? नाम पूर्वस्मिन् दिवसे मध्याह्ने उत्पत्तिं सम्प्राप्य अपरस्मिन् दिवसे यः नाशं प्राप्नोति तं वयम् आकालिकः इति कथयामः इति भावः।
तत्रैव नश्वरः नाम नाशं प्राप्नोति। सः अत्र आकालिकः भवति इति भावः। सम्यक् इति सूत्रे विशेषः। अत्र वार्तिकम् इदानीम् अग्रे वर्तते, तच्च एवमस्ति आकालाट्ठंश्च इति। आकालशब्दात् ठन् प्रत्ययोऽपि भवति इति भावः। तदेव व्याख्याता कथयन् अस्ति। तत्र वार्तिके आकालात् इति पञ्चम्यन्तं वर्तते, ठन् इति प्रथमान्तं वर्तते, च इति अव्ययं वर्तते। कथयति आकालशब्दात् आद्यन्तवचनात् ठन् प्रत्ययः वक्तव्यः इत्यर्थः। चात् ठञ्, ठनपि भवति ठञ् अपि भवति इत्यर्थः। आद्यन्तवचनादेव कथयति आकालिका विद्युत् इति। रूपे तु भेदः नास्ति खलु। कथयति ठनि टाप्, ठञ् तु ङीप्, अतः ङीपि सति आकालिकी इत्यपि भवति इति अर्थः प्रागवत्, अर्थस्तु पूर्ववदेव भवति। एवं खलु। नाम यस्याः उत्पत्तिः जायते परन्तु शीघ्रमेव, किञ्चित् कालात् परं शीघ्रमेव तस्याः विनाशोऽपि भवति। तादृशी एषा विद्युत् या अस्ति सा आकालिका इत्यपि उच्यते। ठनः पक्षे आकालिका भवति, ठञः पक्षे तु तत्र आकालिकी इत्यपि भवति इति भावः। सम्यक् इति एतावान् विशेषः अस्मिन् वार्तिके भवति। तत्र कथयति इति तद्धितेषु प्राग्वतीयस्य ठञः पूर्णोऽवधिः। प्राग्वतीयप्रकरणस्य ठञधिकारः अत्र सम्पन्नः। व्याख्याता अपि कथयति इति तद्धितेषु प्राग्वतीयस्य ठञः पूर्णोऽवधिः। नाम प्राग्वतेष्ठञ् इति यदुक्तं, प्राग्वतीयाधिकारः अपि अत्र सम्पन्नः भवति, ठञधिकारोऽपि, नाम तस्यैव नामान्तरं भवति ठञधिकारः, तस्यापि अत्र सम्पन्नता भवति इति भावः। एवञ्च तद्धितेषु ठञ्विधिप्रकरणस्यास्य द्वितीयः अन्तिमः च पाठः अत्रैव सम्पन्नः भवति। अग्रिमं प्रकरणमादाय वयम् अग्रिमे पाठे मिलामः। अग्रिमं प्रकरणं भावकर्मार्थप्रकरणं भवति, तदग्रे एव पठिष्यते। अद्यतनपाठस्तावत् अत्रैव उपसंह्रियते। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। एवञ्च अत्रैव मङ्गलम् अपि कृतं। नमो नमः।